श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षदाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। श्रीवेङ्कटेशो वासुदेव प्रद्युम्नामितविक्रमः संकर्षणानिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभ वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षो सर्वदेवस्ततो हरिः श्रीनरसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता भूधर पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभू। श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षदाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। श्रीवेङ्कटेशो वासुदेव प्रद्युम्नामितविक्रमः संकर्षणानिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभ वेङ्कटाचलवासनः तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भोवन्तैकमोजगः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्दगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि विद्यते राजद्वारे पटयद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यं लोके तत्तत् प्राप्नोत्त संशयः ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदण्ड्रूणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामि पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश वेङ्कटेश समो देवो न भूरो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारसंवादे वेङ्कटगिरिमहात्म्ये श्रीलक्ष्मी वेङ्कटेशाय नमः। नानाविधपरिमळपत्रपुष्पाक्षतनामावलिपूजां समर्पयामि। हरिणीं सुवर्णरतदश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदा ममावह मावह जातवेदा लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं संवरजानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमवह्वये श्रीर्मा देवी जुजदा तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वह्वये श्रियं चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य बलानि तपसानदन्तमायान्तरायाश्च बाह्या अलक्ष्मी उपहितो मां देवतगः कीर्तिश्च मणिना सह प्रादुर्भूतास्मि कीर्तिमद्यं ददातु मे क्षिप्तिमासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमजमद्यं च सर्वान्निन्न न मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणी ईश्वरे गुं सर्वभूतानां त्वामिहो वह्वये श्रियं कोटिं वाचः सत्यमशीमहि पशूनागुं रूपमन्यः समयि श्रीशयतां यतः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं भाजय मे कुले मातरं पद्ममालिनी आपर्षन्तु जिग्धानि जिक्लेदव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं हिरण्यं यस्यां हिरण्यं प्रभूतं गावो दास्याश्वान् विन्धेयं पुरुषानः यस्य प्रगतो भूत्वा जुहुया दाज्यमन्वहं पञ्चदशसञ्जात्रे कामः सततं जपेद अश्वधायीदगद्युताः रोहन्तु सर्वबीजनवब्रह्मदिशो जयः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मधलायताक्षी विष्णुप्रिये विष्णु पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनवर्णमिदा सुप्रभस्तोत्तरीया लक्ष्मीर्वेङ्गजेन्द्रैर्मणगणयुतैः स्नापिता हेमकुम्भैः नित्यं पद्महस्ता मम गृहे सर्वमाङ्गल्ययुक्ता सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि दुर्गे प्रचोदयात्। भवे भवे नाद भवे भवस्वमान् बहोद्भवाय नमः। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। वनस्पतिदोपेतो गण्डाढ्यो गन्धवत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रदृह्यताम्। साक्षितवृत्तिं दर्शयामि धूपदीपान्तां दर्पयामि नैवेद्यान् निवेदयामि। देवायज्ञमतन्वता ग्रीष्मयुध्मः शरद्भिः त्रिसप्तसमितकृताः अभवन् पुरुषं भजो पुरुषं जातमग्रतः साध्यार्जयश्च ये सर्वौदः अमृतं ऋषदाज्यं पशोगस्तागश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये संहृतं ऋषदाज्यं पशोगस्थागुच्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञ सर्वहुतः ओजस्सामानिजग्निरे छन्दागोंसि जग्निरे तस्मात् तस्मादश्वा अजायन्त गावो जग्निरे तस्मात् तस्माज्जाता अजावय यत्पुरुषं यददुः तदिदाव्यकल्पयन् मुखं कौ बाहू बाहोरोपादावुश्चैदे ब्राह्मणस्य मुखमासीत् बाहोराजन्यकृतः ओरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्र अजायत चन्द्रमा मनसो जातः चक्षुः सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं कृष्णोऽध्यो समवर्धत पद्भ्यां भूमिर्धितिश्रोत्रात् तथा लोकागुं अकल्पयन् वेदाहमेदं वरजं महान्तं आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन यथास्ते दादा पुरस्ताज्यमदाजहार विद्वान् प्रतिदश्रदस्रः तमेवं विद्वान् अमृतः भवति यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजादित्ये नमादित्ये नमादीप्ता नमः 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 कमला नमः कान्ता नमः कामाक्षे नमः क्रोधदम्बा नमः अनुग्रहपदा नमः वां दीप्ताय नमः लोकजोग विनाशिन्ने नमः वरुणाय नमः लोककल्याण निधये निधयेऽग्निनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करणी तटे रमजा रममाणाय वेङ्कटेशाय मङ्गलम्। जातरपरे मदाचार्य पुरोगमे राजाये शत्रुधायास्तु मंगलो। नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यो कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः। अन्तश्चरति भूते जुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः सन्ततापो ज्योतिरसमृतं ब्रह्म भूर्भुवस्सुवरम्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। महादेवी च विद्महे विष्णुपत्नी च यामि। श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षदाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। श्रीवेङ्कटेशो वासुदेव प्रद्युम्नामितविक्रमः संकर्षणानिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभ वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षो सर्वदेवस्ततो हरिः श्रीनरसिंहो महासिंहः सूत्राकार पुरातनः रमानाथो महीभर्ता भूधर पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भोवन्तैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्दगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इति रङ्कीर्तितं यस्य विष्णोर्वदिदेतुतः। त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे शरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इति रङ्कीर्तितं यस्य विष्णोर्वदिदेतुतः। त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्त संशयः। ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणी तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेश वेङ्कटेश समो देवो न भूरो न ध्रुवं ध्रुवं ध्रुवं। पुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये श्री लक्ष्मी वेङ्कटेशाय नमः। नानाविध परिमळपत्रपुष्पाक्षतनामावलि पूजां समर्पयामि। हरिणीं सुवर्णरतदश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदा ममावह मावह जातवेदा लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं कामः संवरुजानः अश्वपूर्वां मृदमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमवह्वये श्रीर्मा देवी जुजदा तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वह्वये श्रियं चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य बलानि तपसानदन्तमायान्तरायाश्च बाह्या अलक्ष्मी उपहितो मां देवतगः कीर्तिश्च मणिना सह प्रादुर्भूतास्मि रास्मेऽस्मिन् कीर्तिमद्यं ददातु मे क्षिप्तिमासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमजमद्यं च सर्वाण्यन्न न मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणी ईश्वरे गुं सर्वभूतानां त्वामिहो वह्वये। समर्पये श्रियं गोतिं वाचः सत्यमशीमहि पशोनागं रूपमन्यः समयिश्रीशयदां यदः कर्दमेन प्रजा भूता महि सम्भव कर्दमा श्रियं वाजय।